पच्चयेन पच्चय मनो धातु च मनोविज्ञान धातु च वर्तन्ति संरूपां मनोनां च ब्रह्माणं निश्चय पच्चयेन पच्चयो उपनिश्चय पच्चयोति पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशलानं धम्मा केशंचि उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं व्यगतानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं केशंचि उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं व्यगतानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा व्यगता धम्मा पश्चिमानं पश्चिमानं व्यगतानं धम्मानं उपनिश्चय पच्चयेन पच्चयो पुरिमा पुरिमा व्यगता धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं पच्चयो आयतनं चक्षुविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो श्रोतायतनं श्रोतविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो कानायतनं कानविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो पच्चयो शब्दायतनं श्रोतविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो शब्दायतनं गानविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो रसायतनं जिह्वविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो स्तम्भायतनं कायविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो रूपायतनं मानं पुरिजतपच्चयेन पच्चयो यंरूपं निर्दाय मनोधातु च मनोविज्ञानधातु च वर्तन्ति संरूपं मनोधातुयं संप्रयुक्तकानं च धम्मानं पुरिजतपच्चयेन पच्चयो मनोविज्ञानधातुयं संप्रयुक्तकानं च धम्मानं सेवन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं आसेवन पच्चयेन पच्चयो पुरिमा पुरिमा कुशला धम्मा पश्चिमानं पश्चिमानं कुशलानं धम्मानं आसेवन पच्चयेन पच्चयो पुरिमा पुरिमा क्रिया व्यगत धम्मा पश्चिमानं पश्चिमानं क्रिया व्यगतानं धम्मानं आसेवन पच्चयेन पच्चयो धम्म पच्चयो भूते कुशला कुशलं धम्मं विपादानं संदानं तदच्चारूपानं धम्म पच्चयेन पच्चयो वेदना संयुक्तकानं धम्मानं संसमुत्थानानं च रूपानं धम्म पच्चयेन पच्चयो विपाक पच्चयो ते विपाक चत्तारो गन्धारोहिणो अयमयं विपाक पच्चयेन पच्चयो आहार पच्चयो ते कवलेकारो आहारो हिंसकायस्स आहार पच्चयेन पच्चयो अर्पिनो आहार संप्रयुक्तकानं धम्मानं संसमुत्थानानं च रूपानं आहार पच्चयेन पच्चयो इंद्रिय पच्चयो ते चक्षुन्द्रियं चक्षुविज्ञानधातुं संप्रयुक्तकानं च धम्मानं इंद्रिय
पच्चयेन पच्चयो सोतीन्द्रियं सोतविज्ञान धातुया तं संपयुक्तकानं च धम्मानं इंद्रियपच्चयेन पच्चयो घानेन्द्रियं घानविज्ञान धातुया तं संपयुक्तकानं च धम्मानं इंद्रियपच्चयेन पच्चयो जिह्वेन्द्रियं जिह्वेन पच्चयो अत्थिपच्चयो ते चत्वारो खण्डार्पिनो अयमयं अत्थिपच्चयेन पच्चयो चत्वारो महाभूत अयमयं अत्थिपच्चयेन पच्चयो ओखन्तिक्कने नामरूपं अयमयं अत्थिपच्चयेन पच्चयो चित्तचेतसिक धम्मा चित्तस्य समुत्थानां रूपाणां अत्थिपच्चयेन पच्चयो महाभूत उपादरूपाणां अत्थिपच्चयेन पच्चयो चक्षायतनं चक्षुविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो सोतायतनं सोतविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो घानायतनं घानविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो जिह्वायतनं जिह्वविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो कायायतनं कायविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो रूपायतनं चक्षुविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो शब्दायतनं सोतविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो गन्धायतनं घानविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो रसायतनं जिह्वविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो उत्तम्बायतनं कायविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो रूपायतनं शब्दायतनं गन्धायतनं रसायतनं उत्तम्बायतनं मनोधातुया तं संपयुक्तकानं च धम्मानं अत्थिपच्चयेन पच्चयो यं रूपं निस्साय मनोधातु च मनोविज्ञान धातु च वर्तन्ते तं रूपं मनोधातुया च अभिगतपच्चयेन पच्चयो महाभूत उपादरूपाणां अभिगतपच्चयेन पच्चयो चक्षायतनं चक्षुविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अभिगतपच्चयेन पच्चयो सोतायतनं सोतविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अभिगतपच्चयेन पच्चयो घानायतनं घानविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अभिगतपच्चयेन पच्चयो कायायतनं कायविज्ञान धातुया तं संपयुक्तकानं च धम्मानं अभिगतपच्चयेन पच्चयो रूपायतनं शब्दायतनं गन्धायतनं रसायतनं उत्तम्बायतनं मनोधातुया तं संपयुक्तकानं च धम्मानं अभिगतपच्चयेन पच्चयो निस्साय मनोधातु च मनोविज्ञान धातु च वर्तन्ते तं पच्चयेन इमं परित्राणोभावेन मह्यं तुह्यं सप्तरोगोपाय उपद्रवान्तराय ओमन्दरादहदो सदुस्वपिनां दुःखदो मनसुमया विनाशमेन्दो मह्यं तुह्यं सप्तमुतलकं सप्पासमितं मह्यं अनुरक्तन्तु दुःखरोगाय वेया सुखसत्त्ववन्तव